श्रीगणेशाय नमः। अथ श्री लक्ष्मी कवचम् विनियोगः। ॐ अस्य श्री लक्ष्मी कवच स्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्री लक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरे विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयद्दात्री धनद्दात्री पाशाक्षमालिनी शुभा हरिप्रिया हरे रामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्रे सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम्। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके। यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्दस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शत्रुबुद्ध्या द्वैमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगे रोगात् विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा तालपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहूनां किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरे विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयद्दात्री धनद्दात्री
पाशाक्षमालिनी शुभा हरे प्रिया हरे रामा जयंकरे महोदरे कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरे महारौद्रे सिद्धिदात्रे शुभंकरे सुखदा मोक्षदा देवी चित्रकूट निवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तिताम् ऊर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सातु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शत्रुबुद्ध्या द्वैमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगे रोगात् विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा तालपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहूनां किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरे विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयद्दात्री धनद्दात्री पाशाक्षमालिनी शुभा हरे प्रिया हरे रामा जयंकरे महोदरे कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरे महारौद्रे सिद्धिदात्रे शुभंकरे सुखदा मोक्षदा देवी चित्रकूट निवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तिताम् ऊर्जपत्रे समालिख्य
रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिं सङ्कटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शत्रुबुद्ध्या द्वैमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगे रोगाद् विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा तालपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहूनां किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरे विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयद्दात्री धनद्दात्री पाशाक्षमालिनी शुभा हरिप्रिया हरे रामा जयङ्करी महोदरी कृष्णपारायणा देवी श्रीकृष्णमनमोहिनी जयङ्करी महारौद्रे सिद्धिदात्री शुभङ्करी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितम् भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिं सङ्कटे विपदे घोरे
तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शत्रुबुद्ध्या द्वैमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगे रोगाद् विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा तालपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहूनां किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नी तु प्रत्यङ्गे सदावतु समेश्वरे विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयद्दात्री धनदात्री पाशाक्षमालिनी शुभा हरे प्रिया हरे रामा जयंकरे महोदरे कृष्णपारायणा देवी श्रीकृष्ण मनमोहिनी जयंकरे महारौद्रे सिद्धिदात्रे शुभंकरे सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तिताम् भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्र धनार्थे लभते धनं मोक्षार्थे मोक्षमाप्नोति कवचस्य प्रसादतः गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत् धारयेद्यपि कण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुवद्भवेत् मृत्युव्याधि भयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पाठयेद्वापि शृणुयाच्छावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम् संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्दस्य जयमाप्नोति निश्चितम् अपुत्रा च तथा वन्द्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं शृणुयाद्यः शत्रुबुद्ध्या द्वैमासो विप्रवक्त्रतः सर्वान् कामान् वाप्नोति सर्वबन्धात् विमुच्यते मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगे रोगाद् विमुच्येत पठनान्मासमध्यतः लिखित्वा भूर्जपत्रे च अथवा तालपत्रके स्थापयेन्नियतं गेहे
नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेत् वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नः सर्वदेवतः बहूनां किमिहोक्तेन सर्वजीवेश्वरेश्वरे आद्यासक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम्।